सर्वेभ्यो नमो नमः। अलंकार परिचयस्य पंचमे अस्मिन् सत्रे अहं ललित पटेलः भवतां सर्वेषां हार्दं स्वागतं करोमि। पूर्वस्मिन् सत्रे अस्माभिः पूर्णोपमायाः षड् उदाहरणानि अवलोकितानि। एवञ्च धर्मलुप्तोपमायाः पञ्चभेदाः सोदाहरणं विवेचिताः। तत्र केचन भेदाः श्रौत्याः आसन्, केचन भेदाः आर्थ्याः आसन्। उपमायाः मुख्यरूपेण भेदद्वयं श्रौति आर्थी च। अत्र अस्माभिः श्रौत्याः आर्थ्याः च विषये केचन अंशाः अवधातव्याः वर्तन्ते। तर्हि कः भेदः श्रौति उपमायाः च आर्थी उपमायाः, तस्मिन् विषये वयम् अत्र अवलोकयामः। एकम् उदाहरणं लिखामि। लक्ष्मणः रामः इव वीरः अस्मिन् उदाहरणे श्रौति उपमा भवति। लक्ष्मणः रामेण समः वीरः। अस्मिन् उदाहरणे आर्थी उपमा भवति। तर्हि कः भेदः द्वयोः? श्रौति उपमा, आर्थी उपमा। तत्र प्रथमः भेदः एवं भवति। श्रौति उपमायां इव, यथा इत्यादयः शब्दाः भवन्ति। इव, यथा इत्यादयः शब्दाः भवन्ति। आर्थी उपमायां तुल्य, सदृश, सम इत्यादयः शब्दाः भवन्ति। अयं प्रथमः भेदः। द्वितीयः भेदः, श्रौति उपमायां इव, यथा इत्यादयः शब्दाः श्रुतिमात्रेण उपमानोपमेययोः साम्यं प्रतिपादयन्ति। यथा अस्मिन् उदाहरणे श्रौति उपमा अस्ति। इव इत्यस्य प्रयोगेण अत्र लक्ष्मणः इति उपमेयं, रामः उपमानं, वीरः साधारण धर्मः। अत्र उपमानोपमेययोः वीरत्वम् इति साधारण धर्मः वर्तते। अत्र इव शब्दः श्रुतिमात्रेणैव उपमानोपमेययोः साम्यं बोधयति। अतः श्रुतिमात्रेण इव, यथा इत्यादयः शब्दाः श्रौति उपमायाम् उपमानोपमेययोः साम्यं बोधयन्ति। आर्थी उपमायां तुल्य, सदृश, सम इत्यादयः शब्दाः अर्थानुसन्धानादेव उपमानोपमेययोः साम्यं प्रतिपादयन्ति। यत्र अत्र लक्ष्मणः उपमेयं, रामः उपमानं, वीरत्वं साधारण धर्मः, सम इत्यस्य प्रयोगेण अत्र आर्थी उपमा। अत्र उपमानोपमेययोः साम्यबोधं समः इति पदेन भवति। अतः द्वितीयः भेदः, श्रौति उपमायां श्रुतिमात्रेण इमे शब्दाः साम्यबोधं कारयन्ति। आर्थी उपमायां तुल्य, सदृश, सम इत्यादयः शब्दाः अर्थानुसन्धानादेव साम्यबोधं प्रतिपादयन्ति। तृतीयः भेदः, अत्र लक्ष्मणः इति उपमेयं, रामः इति उपमानं, द्वयोः मध्ये समानाधिकरणं भवति। समानाधिकरणं भवति। अत्र लक्ष्मणः इत्यत्रापि प्रथमा विभक्ति, रामः इत्यत्रापि प्रथमा विभक्ति। श्रौति उपमायां लक्ष्मणः रामेण समः वीरः। अत्र रामेण इत्यत्र तृतीयान्तं पदं वर्तते। अतः
आर्थी उपमायाम् उपमानं तृतीयान्तं भवति वा षष्ठ्यन्तं भवति, तृतीयान्तं भवति वा षष्ठ्यन्तं भवति। अयमपि भेदः। पुनश्च अन्तिमः भेदः श्रौती उपमायाम् ईव यथा इत्यादयः शब्दाः अव्ययरूपेण प्रवर्तन्ते। अत्र सम सदृश इत्यादयः शब्दाः आर्थी उपमायां विशेषण रूपेण प्रवर्तन्ते। पश्यतु अत्र समः वीरस्य विशेषणं वर्तते, अर्थात् रामसदृशः वीरः, तत्र अपि रामसदृशः इति विशेषण रूपेण प्रवर्तते। एवं चत्वारः भेदाः मया अत्र उक्ताः, ते अपि भेदाः अस्माभिः अवधातव्याः। सम्प्रति वाचक लुप्तोपमा भेदान् वयं सोदाहरणं पश्यामः। मित्राणि, कुत्र भवति वाचक लुप्तोपमा? यस्मिन् वाक्ये वा यस्मिन् काव्ये उपमा प्रतिपादक शब्दानां अनुपादाने वाचक लुप्तोपमा भवति। अर्थात् शब्देन अत्र वाचक शब्दानां उपादानं न क्रियते, तत्र वाचक लुप्तोपमा भवति। वाचक लुप्तोपमा षड्विधा भवति। कथं? समासगा वाचक लुप्तोपमा, कर्मणि क्यच प्रत्यये वाचक लुप्तोपमा, कर्तरि क्यच प्रत्यये वाचक लुप्तोपमा, कर्तरि क्यंग प्रत्यये वाचक लुप्तोपमा, कर्मणि अणमुल प्रत्यये वाचक लुप्तोपमा, कर्तरि अणमुल प्रत्यये वाचक लुप्तोपमा। एवं वाचक लुप्तोपमा षड्विधा भवति। एतेषां सर्वेषाम् अपि भेदानां वयं सोदाहरणं चर्चां करिष्यामः। तत्र प्रथमः भेदः वर्तते समासगा वाचक लुप्तोपमा। अत्र मया एकः श्लोकः लिखितः, एकं पद्यम् अस्ति। अत्र महाभारते द्रोण पर्वणि चंद्रोदय वर्णनम् अत्र कविना कृतं वर्तते। तदेकवारं पश्यामः। ततः कुमुदनाथेन कामिनी गंड पाण्डुना नेत्रानंदेन चंद्रेण माहेन्द्री दिगलंकृता। अस्य श्लोकस्य श्लोकार्थम् अवगच्छामः। चंद्रेण माहेन्द्री दिगलंकृता इति मुख्यं वाक्यं वर्तते। माहेन्द्री अर्थात् प्राची, दिक् दिशा, प्राची दिशा अलंकृता, प्राची दिक् अलंकृता। केन अलंकृता? चंद्रेण। कीदृशेन चंद्रेण अलंकृता? नेत्रानंदेन। नेत्राणाम् आनन्दः, तस्य आनन्दस्य जनकेन चंद्रेण। अतः आनंद जनकेन चंद्रेण प्राची दिशा अलंकृता। अलंकृता अर्थात शोभिता, प्राची दिशा शोभिता। पुनश्च कीदृशेन चंद्रेण? कुमुदनाथेन, अर्थात शीतकमलानां नाथेन स्वामिना नेत्रानंदेन चंद्रेण प्राची दिक् अलंकृता। कथम अलंकृता? तत्र तुलना कृता वर्तते। कामिनी गंड पाण्डुना। अत्र कामिनी गंड पाण्डुना इत्यस्य विग्रहं कुर्मः चेत् एवं वाक्यं भवति। कामिनी गंडः इव पाण्डुः तेन अलंकृता। कामिनी गंडः अर्थात् कामिनी कपोलः। कामिनी कपोलेन इव पाण्डुना माहेन्द्री दिक् अलंकृता। केन? चंद्रेण। अत्र चंद्रः इति उपमेयं वर्तते। एवंच तस्य तुलना कामिनी गंडेन सह कृता, अर्थात कामिनी गंडः कामिनी कपोलः इति उपमानं वर्तते। पाण्डुः इति साधारण धर्मः। अत्र कामिनी गंडः इव पाण्डुः उपमावाचकस्य अप्रयोगः, अर्थात लोपः कृतः। तेन कारणेन अत्र वाचक लुप्तोपमा भवति। अत्र
साधारण धर्म पाण्डु इत्यस्य अत्र समासः वर्तते, अतः समासत्वेन अत्र समासः वाचकलुप्तोपमा भवति। अत्र ईव इति प्रत्ययस्य कामिनी गण्ड पदार्थ अंतर्गतया अत्र शब्देन तस्य प्रयोगः न वर्तते, तेन कारणेन अत्र वाचकलुप्तोपमा भवति। अतः ईव इत्यस्य पदस्य प्रत्यक्षेण कुत्रापि प्रयोगः न कृतः। अतः वाचकलुप्तोपमायाः इदं प्रथमम् उदाहरणं वर्तते। अस्मिन् श्लोके समासः वाचकलुप्तोपमा भवति। इदानीम् अग्रे अन्यान् भेदान् पश्यामः। अत्र मया एकः श्लोकः लिखितः, पश्यतु। पौरं सुतीयति जनं समरान्तरे असौ अन्तः पुरीयति विचित्र चरित्र चंचुः नारीयते समरसिमनि कृपाण पाणेः आलोक्य तस्य लसितानि सपत्नसेना। अस्मिन् श्लोके कस्यचित् राज्यः वर्णनं वर्तते। असौ राजा असौ अन्तः पुरीयति, अर्थात असौ राजा कीदृशः सः विचित्र चरित्र चंचुः, अर्थात विचित्रैः चरित्रैः विदितः असौ राजा पौरं जनं सुतीयति। पौरं जनं पूर्ववासिनं जनं सुतम् इव आचरति इति वाक्यं भवति। असौ राजा पौरं जनं सुतीयति। अर्थात अयं राजाः पूर्ववासिनं जनं सूतम् इव आचरति, सूतम् इव स्नेहेन परिपालयति इत्यर्थः। अत्र सुतीयति इत्यस्य विग्रहं कुर्मः चेत् सूतम् इव आचरति। विग्रहे कृते सति अत्र ईव इत्यस्य प्रयोगः अत्र अवलोक्यते, किन्तु अत्र पौरं जनं सुतीयति इत्यत्र ईव शब्दस्य अप्रयोगः, तेन कारणेन अत्र वाचकलुप्तोपमा भवति। अस्मिन् उदाहरणे पौरः इति उपमेयं, तस्य तुलना केन सह कृता, तर्हि सूतेन सह कृता, अतः सूतः इति उपमानं। द्वयोः एकः साधारण धर्मः भवति, स्नेहेन परिपालयति इति, किन्तु अत्र सूत पदार्थ अंतर्गतया सादृश्यस्य द्योतकः इव शब्दस्य अप्रयोगः, तेन कारणेन अत्र कर्मणि, सूतम् इत्यत्र कर्मणि भवति, कर्मणि क्यच विषया उपमा अस्माभिः बोध्या। अतः कर्मणि क्यच विषया वाचकलुप्तोपमा अस्मिन् उदाहरणे भवति। इदानीं द्वितीयमेकम् उदाहरणं तत्रैव पश्यामः। अग्रे सः राजा, असौ राजा समरान्तरे अन्तः पुरीयति। अतः द्वितीयं वाक्यम् इत्थं भवति, असौ राजा समरान्तरे अन्तः पुरीयति। समरान्तरे युद्ध मध्ये, समर मध्ये अन्तः पुरे इव आचरति इति विग्रहः। अन्तः पुरे इव आचरति, अर्थात अयं राजाः युद्ध मध्ये यथा अन्तःपुरे स्वच्छन्दं विहरति, तथैव
अत्र सम्रान्तरे युद्धे मध्ये अपि विहरति, अतः अन्तःपुरीयति इत्यस्य विग्रहं कुर्मः चेत् अन्तःपुरे इव आचरति। अत्रापि क्यच प्रत्ययः वर्तते अन्तःपुरीयति इत्यत्र। क्यचि च इति सूत्रेण क च इत्यनयोः लोपः भवति, तेन स्थाने इकारस्य आदेशः भवति, अतः अन्तःपुरीयति इति रूपं सिद्धं भवति। वयं नाम धातुः इति वदामः। तस्य विग्रहे अत्र इव इत्यस्य प्रयोगः दृश्यते, किन्तु प्रत्यक्ष रूपेण शब्देन कुत्रापि इव इत्यस्य उपादानं न भवति, अतः वाचकलुप्तोपमा भवति। पुनः अत्र क्यच प्रत्ययेन अत्र अन्तःपुरीयति इत्यत्र अस्माभिः सनाद्यन्त धातुवृत्तित्यः उपमायाः निर्देशकः प्रतिपादकः इव शब्दः न प्रयुक्तः। तेन कारणेन अस्मिन् उदाहरणे आधारे अन्तःपुरे इति आधारे क्यच प्रत्ययः भवति, अतः आधारे क्यच विषया उपमा अस्मिन् उदाहरणे अस्माभिः बोध्या। उदाहरणद्वयम् अवलोकितम्। पौरं जनं सुतीयति इत्यत्र कर्मणि क्यच विषया वाचकलुप्तोपमा। असौ राजा समरान्तरे अन्तःपुरीयति इत्यत्र कर्तरि क्यच विषया वाचकलुप्तोपमा भवति, किन्तु अत्र तृतीयम् एकम् उदाहरणं दत्तम् अस्ति। कृपाणपाणेः तस्य राज्यस्य, कृपाणपाणेः अर्थात् खडकपाणेः खडकधारिणः तस्य राज्यस्य समरसीम्नि लसितानि युद्धे यानी विलसितानि सन्ति, तानि विलोक्य अवलोक्य सपत्नसेना अर्थात शत्रुसेना नारीयते। अत्र सपत्नसेना नारीयते। सपत्नसेना अर्थात शत्रुसेना, शत्रुसेना नारी इव आचरति इति विग्रहः भवति। तस्य राज्यः युद्धमध्ये युद्धभूमौ लसितानि विलसितानि आलोक्य सपत्नसेना शत्रुसेना नारी इव आचरति अर्थात नारी इव वशीभवति। अस्मिन् उदाहरणे शत्रुसेना इति उपमेयम् अस्ति, नारी उपमानं वर्तते। द्वयोः एकः साधारण धर्मः भवति वशीभवनम् इति। एवञ्च अत्र इव इत्यस्य अप्रयोगः नारीयते इत्यत्र क्यङ्ग प्रत्ययः वर्तते। अत्र शत्रुसेना सपत्नसेना कर्तरि क्यङ्ग प्रत्यये अत्र वाचकलुप्तोपमा भवति, अतः इव शब्दस्य अत्र अप्रयोगः कृतः। अत्र अपि सनाद्यन्त वृत्तितः इव शब्दः न प्रयुक्तः। नारीयते इत्यत्र एव इव शब्दस्य प्रतीतिर् भवति, अतः कर्तरि सपत्नसेना कर्तरि क्यङ्ग प्रत्यये कृते अत्र इव शब्दस्य अप्रयोगः, तेन कारणेन वाचकलुप्तोपमा। एवञ्च अत्र कर्तरि क्यङ्ग विषया वाचकलुप्तोपमा अस्माभिः बोध्या। इदानीम् अवशिष्टानि उदाहरणानि वयम् अग्रे पश्यामः। अत्र मया एकः श्लोकः लिखितः। अस्मिन् श्लोके उदाहरणद्वयं वर्तते। कर्मणि अणमुल विषया लुप्तोपमा वाचकलुप्तोपमा एवञ्च कर्तरि अणमुल विषया वाचकलुप्तोपमा। तत्र पूर्वार्धे वयं पश्यामः। मुधे निदाग गर्मांशु दर्शं पश्यन्ति तं परे। तं नृपं परे अर्थात शत्रवः निदाग गर्मांशु इव पश्यन्ति। मुधे अर्थात युद्धे, अर्थात अस्मिन् उदाहरणे एवं भावार्थः भवति। युद्धे मुधे शत्रवः परे अर्थात शत्रवः तं नृपं निदाग गर्मांशुः इव अर्थात निदाग गर्मांशुः अर्थात सूर्यः, ग्रीष्म सूर्यः
ग्रीष्म सूर्यं यथा पश्यन्ति तथा तं पश्यन्ति। अस्मिन् उदाहरणे तम् इति उपमेयं भवति। निदांग घर्मांशुः अर्थात ग्रीष्म सूर्यः इति उपमानम् अस्ति। द्वयोः एकः साधारण धर्मः वर्तते, दर्शनम् इति साधारण धर्मः। एवञ्च अस्मिन् उदाहरणे अस्य विग्रहं कुर्मः चेत् एवं विग्रहवाक्यं भवति। निदाग घर्मांशु इव पश्यति। निदाग घर्मांशुं इव पश्यन्ति इति विग्रहे उपमाने कर्मणि च इति सूत्रेण निदाग घर्मांशुं इति कर्म उपपदे सति अत्र दृश्य धातोः अणमूल प्रत्ययः भूत्वा निदाग घर्मांशुं इति अव्ययपदं सिद्धं भवति। अस्मिन् उदाहरणे इव इत्यस्य अप्रयोगः केन कारणेन अप्रयोगः तर्हि कृदन्तवृत्त्या अत्र निदाग घर्मांशु दर्शनम् इत्यत्र इव शब्दस्य प्रयोगः न वर्तते। अतः अत्र वाचक लुप्तोपमा भवति। पुनः अत्र अस्माभिः अवलोकितम् अणमूल प्रत्ययः भवति। अतः कर्मणि निदाग घर्मांशुम् इति कर्मणि अणमूल प्रत्ययः भूत्वा अत्र अणमूल विषया वाचक लुप्तोपमा भवति। तथैव इदानीम् अग्रे अन्तिमम् उदाहरणं पश्यामः। सः राजा पुनः पार्थ संचारं संचरति। अवनीपतिः अर्थात राजा। सः राजा पुनः पार्थ संचारं संचरति अर्थात युद्धे यथा पार्थः अर्जुनः संचरति तथा सः अपि संचरणं करोति। अस्मिन् उदाहरणे सः राजा इति उपमेयं, पार्थः इति उपमानं, संचरणम् इति साधारण धर्मः। अत्र पार्थ संचारम् इति पार्थ इव संचरति इति विग्रहे अत्र इव इत्यस्य लोपः। पुनश्च अत्र कर्तरि पार्थ इति कर्तरि अत्र अणमूल प्रत्ययः भवति। अतः अत्र अपि उपमावाचकस्य अनुपादानेन वाचक लुप्तोपमा भवति। किन्तु अत्र कर्तरि अणमूल प्रत्ययः भूत्वा अत्र पार्थ संचारम् इति रूपं सिद्धं भवति। अतः संचारस्य अणमूल कर्तरि पार्थे अत्र इव इत्यस्य बोधः भवति। अतः इव इत्यस्य अत्र अप्रयोगात् अस्मिन् उदाहरणे अणमूल प्रत्यय कर्तरि अणमूल प्रत्यय वाचक लुप्तोपमा भवति। मित्राणि, अस्माभिः वाचक लुप्तोपमायाः षड् उदाहरणानि अवलोकितानि। किन्तु मम्मटस्य खण्डनं कुर्वन् विश्वनाथः साहित्य दर्पणे एतेषां वाचक लुप्तोपमा भेदानां सर्वेषाम् अन्तर्भावः धर्म लुप्तोपमा मध्ये करोति। अतः धर्म लुप्तोपमायाः तस्य मतानुसारं 10 भेदाः भवन्ति। अत्र ये षड् प्रकाराः अस्माभिः उक्ताः तेभ्यः समासगां विहाय अन्ये 5 भेदानां अन्तर्भावः सः धर्म लुप्तोपमायां करोति। अतः धर्म लुप्तोपमायाः 5 प्रकाराः अस्माभिः उक्ताः। एवञ्च समासगां विहाय अन्ये 5 भेदाः अपि धर्म लुप्तोपमायाः भवन्ति इति तस्य कथनं भवति। अतः तस्य मतानुसारं धर्म लुप्तोपमायाः 10 भेदाः। किन्तु मम्मटाचार्यस्य मतानुसारं 5 भेदाः धर्म लुप्तोपमायाः, एते 6 भेदाः वाचक लुप्तोपमायाः भवन्ति। धन्यवादाः।